प्रिय मित्रों, नमस्कार। नवरात्रि के तीसरे दिन माँ चंद्रघंटा की पूजा की जाती है, जिनका स्वरूप सौम्य और शांतिपूर्ण होने के साथ साथ अत्यंत शक्तिशाली भी है। देवी चंद्रघंटा को शक्ति और साहस की देवी माना जाता है। इनके मस्तक पर घंटे के आकार का अर्धचंद्र सुशोभित रहता है, जिस कारण इन्हें चंद्रघंटा नाम से पुकारा जाता है। आज के इस स्तोत्र में हम आपको देवी चंद्रघंटा के मंत्र, ध्यान, स्तोत्र, कवच का पाठ श्रवण कराएंगे। पिंडज प्रवरारूढ़ा चंद्रकोपास्त्रकैर्युता प्रसादं तनुतां मह्यं चंद्रघंटेति विश्रुता वंदे वांछितलाभाय चंद्रार्धकृतशेखरां सिंहारूढ़ां दशभुजां चंद्रघंटां यशस्विनीं काञ्जनाभां मणिपुरस्थितां तृतीयदुर्गां त्रिनेत्रां खड्गगदा त्रिशूलचापधरां पद्मकमण्डलो मालावराभयकरां पट्टाम्बरपरिघानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां बिम्बाधारां कान्तं कपोलां तुङ्गकुचां कमनीयां लावण्यां क्षीणकटिं नितम्बनीम् आपदुद्धारिणीं त्वां हि आद्याशक्तिः शुभापरा अणिमादिसिद्धिदात्रे चंद्रघंटे प्रणमाम्यहम्। चंद्रमुखी इष्टदात्रे इष्टमन्त्रस्वरूपिणी धनदात्र्यानन्ददात्रे चंद्रघंटे प्रणमाम्यहम्। नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनी सौभाग्यारोग्यदायिनी चंद्रघंटे प्रणमाम्यहम्। रहस्यं शृणु वक्ष्यामि शैवेशे कमलानने श्रीचंद्रघंटा कवचं सर्वसिद्धिप्रदायकम्। विना न्यासं विना विनियोगं विना शापोद्धारं विना होमं स्नानं शौचादिकं नास्ति श्रद्धा मात्रेण सिद्धिदम्। कुशिष्याय कुटिलाय वंचकाय निंदाकाय च न दातव्यं न दातव्यं न दातव्यं कदाचन। पिंडज प्रवरारूढ़ा चंद्रकोपास्त्रकैर्युता प्रसादं तनुतां मह्यं चंद्रघंटेति विश्रुता वंदे वांछितलाभाय चंद्रार्धकृतशेखरां सिंहारूढ़ां दशभुजां चंद्रघंटां यशस्विनीं काञ्जनाभां मणिपुरस्थितां तृतीयदुर्गां त्रिनेत्रां खड्गगदा त्रिशूलचापधरां पद्मकमण्डलो मालावराभयकरां पट्टाम्बरपरिघानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां बिम्बाधारां कान्तं कपोलां तुङ्गकुचां कमनीयां लावण्यां क्षीणकटिं नितम्बनीम् आपदुद्धारिणीं त्वां हि आद्याशक्तिः शुभापरा अणिमादिसिद्धिदात्रे चंद्रघंटे प्रणमाम्यहम्। चंद्रमुखी इष्टदात्रे इष्टमन्त्रस्वरूपिणी धनदात्र्यानन्ददात्रे चंद्रघंटे प्रणमाम्यहम्। नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनी सौभाग्यारोग्यदायिनी चंद्रघंटे प्रणमाम्यहम्।
रहस्यं शृणु वक्ष्यामि शैवेशे कमलानने श्रीचन्द्रघण्टाकवचं सर्वसिद्धिप्रदायकम् विना न्यासं विना विनियोगं विना शापोद्धारं विना होमं स्नानं शौचादिकं नास्ति श्रद्धामात्रेण सिद्धिदम् कुशिष्याय कुटिलाय वञ्चकाय निन्दाकाय च न दातव्यं न दातव्यं न दातव्यं कदाचन। पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुतां मह्यं चन्द्रघण्टेति विश्रुता वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढां दशभुजां चन्द्रघण्टां यशस्विनीं काञ्जनाभां मणिपुरस्थितां तृतीयदुर्गां त्रिनेत्रां खड्गगदा त्रिशूलचापधरां पद्मकमण्डलो मालावराभयकरां पट्टाम्बरपरिघानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां बिम्बाधारां कान्तं कपोलां तुङ्गकुचां कमनीयां लावण्यां क्षीणकटिं नितम्बनीम् आपदुद्धारिणीं त्वां हि आद्याशक्तिः शुभापरा अणिमादिसिद्धिदात्रे चन्द्रघण्टे प्रणमाम्यहम् चन्द्रमुखी इष्टदात्रे इष्टमन्त्रस्वरूपिणी धनदात्र्यानन्ददात्रे चन्द्रघण्टे प्रणमाम्यहम् नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनी सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम् रहस्यं शृणु वक्ष्यामि शैवेशे कमलानने श्रीचन्द्रघण्टाकवचं सर्वसिद्धिप्रदायकम् विना न्यासं विना विनियोगं विना शापोद्धारं विना होमं स्नानं शौचादिकं नास्ति श्रद्धामात्रेण सिद्धिदम् कुशिष्याय कुटिलाय वञ्चकाय निन्दाकाय च न दातव्यं न दातव्यं न दातव्यं कदाचन। पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुतां मह्यं चन्द्रघण्टेति विश्रुता वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढां दशभुजां चन्द्रघण्टां यशस्विनीं काञ्जनाभां मणिपुरस्थितां तृतीयदुर्गां त्रिनेत्रां खड्गगदा त्रिशूलचापधरां पद्मकमण्डलो मालावराभयकरां पट्टाम्बरपरिघानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां बिम्बाधारां कान्तं कपोलां तुङ्गकुचां कमनीयां लावण्यां क्षीणकटिं नितम्बनीम् आपदुद्धारिणीं त्वां हि आद्याशक्तिः शुभापरा अणिमादिसिद्धिदात्रे चन्द्रघण्टे प्रणमाम्यहम् चन्द्रमुखी इष्टदात्रे इष्टमन्त्रस्वरूपिणी धनदात्र्यानन्ददात्रे चन्द्रघण्टे प्रणमाम्यहम् नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनी सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम् रहस्यं शृणु वक्ष्यामि शैवेशे कमलानने श्रीचन्द्रघण्टाकवचं
सर्वसिद्धिप्रदायकम् विना न्यासं विना विनियोगं विना शापोद्धारं विना होमं स्नानं शौचादिकं नास्ति श्रद्धा मात्रेण सिद्धिदम् कुशिष्याय कुटिलाय वञ्चकाय निन्दाकाय च न दातव्यं न दातव्यं न दातव्यं कदाचन पिण्डज प्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुतां मह्यं चन्द्रघण्टेति विश्रुता वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढां दशभुजां चन्द्रघण्टां यशस्विनीं काञ्जनाभां मणिपुरस्थितां तृतीयदुर्गां त्रिनेत्रां खड्गगदा त्रिशूलचापधरां पद्मकमण्डलो मालावराभयकरां पट्टाम्बरपरिघानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां बिम्बाधारां कान्तं कपोलां तुङ्गकुचां कमनीयां लावण्यां क्षीणकटिं नितम्बनीम् आपदुद्धारिणीं त्वां हि आद्याशक्तिः शुभापरा अणिमादिसिद्धिदात्रे चन्द्रघण्टे प्रणमाम्यहम् चन्द्रमुखी इष्टदात्रे इष्टमन्त्रस्वरूपिणी धनदात्र्यानन्ददात्रे चन्द्रघण्टे प्रणमाम्यहम् नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनी सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम् रहस्यं शृणु वक्ष्यामि शैवेशे कमलानने श्रीचन्द्रघण्टाकवचं सर्वसिद्धिप्रदायकम् विना न्यासं विना विनियोगं विना शापोद्धारं विना होमं स्नानं शौचादिकं नास्ति श्रद्धा मात्रेण सिद्धिदम् कुशिष्याय कुटिलाय वञ्चकाय निन्दाकाय च न दातव्यं न दातव्यं न दातव्यं कदाचन पिण्डज प्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुतां मह्यं चन्द्रघण्टेति विश्रुता वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढां दशभुजां चन्द्रघण्टां यशस्विनीं काञ्जनाभां मणिपुरस्थितां तृतीयदुर्गां त्रिनेत्रां खड्गगदा त्रिशूलचापधरां पद्मकमण्डलो मालावराभयकरां पट्टाम्बरपरिघानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां बिम्बाधारां कान्तं कपोलां तुङ्गकुचां कमनीयां लावण्यां क्षीणकटिं नितम्बनीम् आपदुद्धारिणीं त्वां हि आद्याशक्तिः शुभापरा अणिमादिसिद्धिदात्रे चन्द्रघण्टे प्रणमाम्यहम् चन्द्रमुखी इष्टदात्रे इष्टमन्त्रस्वरूपिणी धनदात्र्यानन्ददात्रे चन्द्रघण्टे प्रणमाम्यहम् नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनी सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम् रहस्यं शृणु वक्ष्यामि शैवेशे कमलानने श्रीचन्द्रघण्टाकवचं सर्वसिद्धिप्रदायकम् विना न्यासं विना विनियोगं
विना शापोद्धारं विना होमं स्नानं शौचादिकं नास्ति श्रद्धामात्रेण सिद्धिदम् कुशिष्याय कुटिलाय वञ्चकाय निन्दाकाय च न दातव्यं न दातव्यं न दातव्यं कदाचन। पिण्डज प्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुतां मह्यं चन्द्रघण्टेति विश्रुता वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढां दशभुजां चन्द्रघण्टां यशस्विनीं काञ्जनाभां मणिपुरस्थितां तृतीयदुर्गां त्रिनेत्रां खड्गगदा त्रिशूलचापधरां पद्मकमण्डलो मालावराभयकरां पट्टाम्बरपरिघानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां बिम्बाधारां कान्तं कपोलां तुङ्गकुचां कमनीयां लावण्यां क्षीणकटिं नितम्बनीम् आपदुद्धारिणीं त्वां हि आद्याशक्तिः शुभापरा अणिमादिसिद्धिदात्रे चन्द्रघण्टे प्रणमाम्यहम् चन्द्रमुखी इष्टदात्रे इष्टमन्त्रस्वरूपिणी धनदात्र्यानन्ददात्रे चन्द्रघण्टे प्रणमाम्यहम् नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनी सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम् रहस्यं शृणु वक्ष्यामि शैवेशे कमलानने श्रीचन्द्रघण्टाकवचं सर्वसिद्धिप्रदायकम् विना न्यासं विना विनियोगं विना शापोद्धारं विना होमं स्नानं शौचादिकं नास्ति श्रद्धामात्रेण सिद्धिदम् कुशिष्याय कुटिलाय वञ्चकाय निन्दाकाय च न दातव्यं न दातव्यं न दातव्यं कदाचन। पिण्डज प्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुतां मह्यं चन्द्रघण्टेति विश्रुता वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढां दशभुजां चन्द्रघण्टां यशस्विनीं काञ्जनाभां मणिपुरस्थितां तृतीयदुर्गां त्रिनेत्रां खड्गगदा त्रिशूलचापधरां पद्मकमण्डलो मालावराभयकरां पट्टाम्बरपरिघानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां बिम्बाधारां कान्तं कपोलां तुङ्गकुचां कमनीयां लावण्यां क्षीणकटिं नितम्बनीम् आपदुद्धारिणीं त्वां हि आद्याशक्तिः शुभापरा अणिमादिसिद्धिदात्रे चन्द्रघण्टे प्रणमाम्यहम् चन्द्रमुखी इष्टदात्रे इष्टमन्त्रस्वरूपिणी धनदात्र्यानन्ददात्रे चन्द्रघण्टे प्रणमाम्यहम् नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनी सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम् रहस्यं शृणु वक्ष्यामि शैवेशे कमलानने श्रीचन्द्रघण्टाकवचं सर्वसिद्धिप्रदायकम् विना न्यासं विना विनियोगं विना शापोद्धारं विना होमं स्नानं शौचादिकं नास्ति
श्रद्धामात्रेण सिद्धिदम् कुशिष्याय कुटिलाय वञ्चकाय निन्दाकाय च न दातव्यं न दातव्यं न दातव्यं कदाचन। पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुतां मह्यं चन्द्रघण्टेति विश्रुता वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढां दशभुजां चन्द्रघण्टां यशस्विनीं काञ्जनाभां मणिपुरस्थितां तृतीयदुर्गां त्रिनेत्रां खड्गगदा त्रिशूलचापधरां पद्मकमण्डलो मालावराभयकरां पट्टाम्बरपरिघानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां बिम्बाधारां कान्तं कपोलां तुङ्गकुचां कमनीयां लावण्यां क्षीणकटिं नितम्बनीम् आपदुद्धारिणीं त्वां हि आद्याशक्तिः शुभापरा अणिमादिसिद्धिदात्रे चन्द्रघण्टे प्रणमाम्यहम् चन्द्रमुखी इष्टदात्रे इष्टमन्त्रस्वरूपिणी धनदात्र्यानन्ददात्रे चन्द्रघण्टे प्रणमाम्यहम् नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनी सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम् रहस्यं शृणु वक्ष्यामि शैवेशे कमलानने श्रीचन्द्रघण्टाकवचं सर्वसिद्धिप्रदायकम् विना न्यासं विना विनियोगं विना शापोद्धारं विना होमं स्नानं शौचादिकं नास्ति श्रद्धामात्रेण सिद्धिदम् कुशिष्याय कुटिलाय वञ्चकाय निन्दाकाय च न दातव्यं न दातव्यं न दातव्यं कदाचन। पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुतां मह्यं चन्द्रघण्टेति विश्रुता वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढां दशभुजां चन्द्रघण्टां यशस्विनीं काञ्जनाभां मणिपुरस्थितां तृतीयदुर्गां त्रिनेत्रां खड्गगदा त्रिशूलचापधरां पद्मकमण्डलो मालावराभयकरां पट्टाम्बरपरिघानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां बिम्बाधारां कान्तं कपोलां तुङ्गकुचां कमनीयां लावण्यां क्षीणकटिं नितम्बनीम् आपदुद्धारिणीं त्वां हि आद्याशक्तिः शुभापरा अणिमादिसिद्धिदात्रे चन्द्रघण्टे प्रणमाम्यहम् चन्द्रमुखी इष्टदात्रे इष्टमन्त्रस्वरूपिणी धनदात्र्यानन्ददात्रे चन्द्रघण्टे प्रणमाम्यहम् नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनी सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम् रहस्यं शृणु वक्ष्यामि शैवेशे कमलानने श्रीचन्द्रघण्टाकवचं सर्वसिद्धिप्रदायकम् विना न्यासं विना विनियोगं विना शापोद्धारं विना होमं स्नानं शौचादिकं नास्ति श्रद्धामात्रेण सिद्धिदम् कुशिष्याय कुटिलाय वञ्चकाय निन्दाकाय च
न दातव्यं न दातव्यं न दातव्यं कदाचन। पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुतां मह्यं चन्द्रघण्टेति विश्रुता। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढां दशभुजां चन्द्रघण्टां यशस्विनीं। काञ्जनाभां मणिपुरस्थितां तृतीयदुर्गां त्रिनेत्रां खड्गगदा त्रिशूलचापधरां पद्मकमण्डलो मालावराभयकरां। पट्टाम्बरपरिघानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां। प्रफुल्लवदनां बिम्बाधारां कान्तं कपोलां तुङ्गकुचां कमनीयां लावण्यां क्षीणकटिं नितम्बनीम्। आपदुद्धारिणीं त्वां हि आद्याशक्तिः शुभापरा अणिमादिसिद्धिदात्रे चन्द्रघण्टे प्रणमाम्यहम्। चन्द्रमुखी इष्टदात्रे इष्टमन्त्रस्वरूपिणी धनदात्र्यानन्ददात्रे चन्द्रघण्टे प्रणमाम्यहम्। नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनी सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम्। रहस्यं शृणु वक्ष्यामि शैवेशे कमलानने श्रीचन्द्रघण्टाकवचं सर्वसिद्धिप्रदायकम्। विना न्यासं विना विनियोगं विना शापोद्धारं विना होमं स्नानं शौचादिकं नास्ति श्रद्धामात्रेण सिद्धिदम्। कुशिष्याय कुटिलाय वञ्चकाय निन्दाकाय च न दातव्यं न दातव्यं न दातव्यं कदाचन।